ॐ शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकाळम् ओङ्कारममलेश्वरं प्रज्वल्यं वैद्यनाथं च ढाकिन्यां भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यन्तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कृष्णेशं च विशालके एतानि ज्योतिर्लिङ्गानि सायं प्रातपटे नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। శివానందలహరి. దీంట్లో 100 శ్లోకాలు ఉంటాయి. ఈ వీడియోలో 1 నుంచి 50 వరకు నేర్చుకుందాము. ప్రతి అక్షరాన్ని గమనిస్తూ పదాలుగా నేర్చుకోండి. మెల్లిగా చదువుతూ మధ్యలో కామాలు పెట్టుకున్నట్టయితే స్లోగా వెళ్ళడం వల్ల అక్షరాలు మిస్ అవ్వకుండా ఉంటాయి. స్లోగా చదవండి అందరూ కూడా. శివానందలహరి 1వ శ్లోకం. కళాభ్యాం చూడాలంకృత శశికళాభ్యాం నిజతపః ఫలాభ్యాం భక్తేషు ప్రకటితఫలాభ్యాం భవతు మే శివాభ్యామస్తోక త్రిభువన శివాభ్యాం హృదే పునర్భవాభ్యాం ఆనందస్ఫురదనుభవాభ్యాం నతిరియం గలంతి శంభో त्वच्चरितसरितः किल्बिषरजो दलन्ति धीकुल्या सरणिषु पतन्ति विजयतां दिशन्ति संसार भ्रमणपरितापोपशमनं वसन्ति मच्चेतो हृदभुवि शिवानन्दलहरी त्रयीवेद्यं हृद्यं त्रिपुरहरमाद्यं त्रिनयनं जटाभारोदारं चलदुरगहारं मृगधरं महादेवं देवं मयि सदयभावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदि भजे। सहस्रं वर्तन्ते जगति विबुधाः क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलं हरिब्रह्मादीनाम् अपि निकटभाजामसुलभं चिरं याचे शम्भो शिव तव पदाम्भोजभजनं। स्मृतौ शास्त्रे वैद्ये शकुनकविता गानफणितौ पुराणे मन्त्रे वा स्तुतिनटनहास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञा प्रथितकृपया पालय विभो। घटो वा मृत्पिण्डो वाप्यणुरपि च धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरति किं घोरशमनं वृथा कण्ठक्षोभं वहसि तरसा तर्कवचसा पदाम्भोजं शम्भो भज परमसौख्यं व्रजसुधीः मनस्ते पादाब्जे निवसतु वचः स्तोत्रफणितौ करोश्चाभ्यश्चायां श्रुतिरपि कथा कर्णनविधौ तव ध्याने बुद्धिर्नयनयुगलं मूर्तिविभवे परग्रन्थान् कैर्वा परमशिव जाने परमतः यथा बुद्धिशुक्तो रजतमिति काचास्मणिमणिः जले पैष्ठे क्षीरं भवति मृगतृष्णासु सलिलं तथा देवभ्रान्त्या
भजति भवदन्यं जडजनो महादेवेशं त्वां मनसि च न मत्वा पशुपते गभीरे कासारे विशति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्थं जडमतिः समर्प्यैकं चेत सरसिजम् उमानाथ भवते सुखेनावस्थातुं जन इह न जानाति किमहो नरत्वं देवत्वं नगवनमृगत्वं मशकता पशुत्वं कीटत्वं भवतु विहगत्वादिजननं सदा त्वत्पादाब्ज स्मरणपरमानन्दलहरी विहारासक्तं चेत् हृदभुहि मिह किं तेन वपुषा वटुर्वा गेही वा यतिरपि जटी वा तदितरो नरो वा यः कश्चिद्भवतु भव किं तेन भवति यदीयं हृत्पद्मं यदि भवदधीनं पशुपते तदीयस्त्वं शम्भो भवसि भवभारं च वहसि गुहायां गेहे वा बहिरपि वने वा त्रिशिखरे जले वा वह्नौ वा वसतु वसतेः किं वद फलं सदा यस्यैवान्तः करणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी असारे संसारे निजभजनदूरे जडधिया भ्रमन्तं मामन्दं परमकृपया पातुमुचितं मदन्यः को दीनस्तव कृपणरक्षाति निपुणः त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिमिः उपेक्षा नो चेत् किं न हरसि भवध्यानविमुखां दुराशा भूयिष्ठां विधिलिपिमशक्तो यदि भवान् शिरस्तद्वैधात्रं न खलु सुवृत्तं पशुपते कथं वा निर्यत्नं करनखमुखेनैव लुलितं विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरा चतुष्कं संरक्ष्यं स खलु भुवि दैन्यं लिखितवान् विचारः को वा मां विशदकृपया पाति शिवते कटाक्षव्यापारः स्वयमपि च दीनावनपरः फलाद्वा पुण्यानां मयि करुणया वा त्वयि विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलं कथं पश्येयं मां स्थगयति नमः सम्भ्रमजुषां निलिम्पानां श्रेणिर्निजकनकमाणिक्यमकुटैः त्वमेको लोकानां परमफलदो दिव्यपदवीं वहन्तस्त्वन्मूलां पुनरपि भजन्ते हरिमुखाः कियद्वा दाक्षिण्यं तव शिवमदाशा च कियती कदा वा मद्रक्षां वहसि करुणापूरितदृशा दुराशा भूयिष्ठे दुरधिकृपगृहद्वारघटके दुरन्ते संसारे दुरितनिलये दुःखजनके मदायासं किं न व्यपनयसि कस्योपकृतये वदेयं प्रीतिश्चेत् तव शिवकृतार्थाः खलु वयं सदा मोहाटव्यां चरति युवतीनां कुचगिरौ नटत्याशा शाखास्फटिति झटिति स्वैरमभितः कपालिन् भिक्षो मे हृदयकपिमत्यन्तचपलं दृढं भक्त्या भद्वा शिव भवदधीनं कुरु विभो
धृतिस्तम्भाधारं दृढगुणनिबद्धां सगमनां विचित्रां पद्माढ्यां प्रतिदिवससन्मार्गघटितां स्मरारे मच्छेतः स्फुटपटकुटीं प्राप्य विशदां जयस्वामिन् शक्त्या सह शिवगणैः सेवितविभो प्रलोभाद्यैः अर्धाहरणपरतन्त्रोद्धनिगृहे प्रवेशोद्युक्तः सन् भ्रमति बहुधा तस्करपते इमं चेतश्चोरं कथमिह सहे शङ्कर विभो तवाधीनं कृत्वा मयि निरपराधे कुरु कृपां करोमि त्वत्पूजां स्वपदि सुखदो मे भव विभो विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम् अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो कदा वा कैलासे कनकमणिसौधे सह गणैः वसन् शम्भोरग्रे स्फुटघटितमूर्धाञ्जलिपुटः विभो साम्ब स्वामिन् परमशिव पाहीति निगदन् विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुखतः स्तवैर्ब्रह्मादीनां जय जय वचोभिः नियमानां गणानां केलीभिः मदकमलमक्षोऽस्य ककुदी स्थितं नीलग्रीवं त्रिनयनम् उमाश्लिष्टवपुषं कदा त्वां पश्येयं करधृतमृगं खण्डपरशुं कदा वा त्वां दृष्ट्वा गिरिशतव भाव्याङ्घ्रियुगलं गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहन् समाश्लिष्याघ्राय स्फुटजलजगन्धान् परिमलान् अलभ्यां ब्रह्माद्यैः मुदमनुभविष्यामि हृदये करस्ते हेमाद्रौ गिरिशनिकटस्थे धनपतौ गृहस्थे स्वर्भूजाम् अमरसुरभिचिन्तामणिगणे शिरस्ते शीतांशौ चरणयुगलस्थे अखिलशुभे कमर्थं दास्येऽहं भवतु भवदर्थं मम मनः सारूप्यं तव पूजने शिवमहादेवेति संकीर्तने सामीप्यं शिवभक्ति दुर्यजनता सांगत्य संभाषणे सालोक्यं च चराचरात्मक तनुध्याने भवानी पते सायुज्यं मम सिद्धिमत्र भवति स्वामिन् कृतार्थोऽस्म्यहं त्वत्पादाम्बुजम् अर्चयामि परमं त्वां चिन्तयाम्यहं त्वत्पादाम्बुजम् अर्चयामि परमं त्वां चिन्तयाम्यन्वहं त्वामीशं शरणं व्रजामि वचसा त्वामेव याचे विभो वीक्षामे दिश चाक्षुषीं सकरुणां दिव्यैश्चिरं प्रार्थितां शम्भो लोकगुरो मदीयमनसः सौख्योपदेशं कुरु वस्त्रोद्धूतविधौ सहस्रकरता पुष्पार्चने विष्णुता गन्धे गन्धवहात्मतान्नपचने बहिर्मुखाध्यक्षता पात्रे काञ्चनगर्भतास्ति मयि चेत् बालेन्दुचूडामणे शुश्रूषां करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरो नालं वा परमोपकारकमिदं त्वेकं पशूनां पते पश्यन् कुक्षिगतां चराचरगणान् बाह्यस्थितां रक्षितुं सर्वामर्त्यपलायनौषधम् अतिज्वालाकरं भीकरं निक्षिप्तं गरलं गलेन गलितं नोद्गीर्णमेव त्वया
ज्वालोग्रः सकलामरातिभयदः क्ष्वेलः कथं वा त्वया दृष्टः किं च करे धृतः करतले किं पक्वजम्भूफलं जिह्वायां निहितश्च सिद्धघृटिका वाकण्णदेशे भृतः किं तेन नीलमणिर्विभूषणमयं शम्भो महात्मन् वद नालं वा सकृदेव देव भवत सेवानतिर्वानुतिः पूजा वा स्मरणं कथाश्रवणम् अप्यालोकनमादृशां स्वामिन्नस्थिरदेवतानुसरणा यासेन किं लभ्यते का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयं तदा किं ब्रूमस्तव साहसं पशुपते कस्यास्ति शम्भो भवा धैर्यं चेदृशमात्मनः स्थितिरियं चान्यैः कथं लभ्यते भ्रश्यद्देवगणं तसन्मुनिगणं नश्यत्प्रपञ्चं लयं पश्यन्निर्भय एक एव विहरत्या आनन्दसान्द्रो भवान् योगक्षेमधुरं धरस्य सकलः श्रेयः प्रदोद्योगिनो दृष्टादृष्टमतोपदेशकृतिनो बाह्यन्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया शम्भो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यन्वहम् भक्तो भक्तिगुणावृते मुदमृता पूर्णे प्रसन्ने मनः कुम्भे साम्बतवाङ्घ्रि पल्लवयुगं संस्थाप्य संवित्फलं सत्वं मन्त्रमुदीरयन्निज शरीरागारशुद्धिं वहन् पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादयन् आम्नायां बुधिमादरेण सुमनसङ्घासमुद्यन्मनो मन्थानं दृढभक्तिरज्जुसहितं कृत्वा मथित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमतां नित्यानन्दसुधां निरन्तररमासौभाग्यमातन्वते प्राक्पुण्याचलमार्गदर्शित सुधामूर्तिः प्रसन्नशिवः सोमः सद्गुणसेवितो मृगधरः पूर्णास्तमो मोचकः चेतः पुष्करलक्षितो भवति चेदानन्दपाथो निधिः प्रागल्भ्येन विजृम्भते सुमनसां वृत्तिस्तदा जायते धर्मो मे चतुरङ्ग्रिकः सुचरितः पापं विनाशं गतं कामक्रोधमदादयो विगलिताः कालाः सुखाविश्रुताः ज्ञानानन्दमहौषधिः सुफलिता कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते धीयन्त्रेण वचो घटेन कविता कुल्योपकुल्याक्रमैः आनीतैश्च सदाशिवस्य चरितां भोराशिदिव्यामृतैः हृत्केदारहृताश्च भक्तिकलमाः साफल्यमातन्वते दुर्भिक्षान् मम सेवकस्य भगवन् विश्वेशभीतिः कुतः पापोत्पातविमोचनाय रुचिरै ऐश्वर्याय मृत्युञ्जया स्तोत्रध्याननतिप्रदक्षिण सपर्यालोकनाकर्णने जिह्वाचित्तशिरोङ्घ्रिहस्तनयना श्रोत्रैरहं प्रार्थितो मामज्ञापय तन्निरूपया मुहुर्मामेव चः गाम्भीर्यं परिखापदं घनधृतिः प्राकार उद्यद्गुणा स्तोमश्चाप्तफलं घनेन्द्रियचयो
द्वाराणि देहे स्थितः वेद्यावस्तुसमृद्धिरित्यरखिल सामग्री समेते सदा दुर्गातिप्रियदेवमामकमनो दुर्गे निवासं कुरु मा गच्छत्वमितस्ततो गिरिशद्भो मय्येव व्यावासं कुरु स्वामिन्नादिकिरातमामकमनः कान्तारसीमान्तरे वर्तन्ते बहुशो मृगामदजुषो मात्सर्यमोहादयः तान् हत्वा मृगया विनोदरुचिता लाभं च सम्प्राप्यसि करलग्नः मृगः करीन्द्रः भङ्गो घनशूर्धालविखण्डनोस्तजन्तुः गिरिशो विषादाकृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतोभिः छन्दश्शाखिशिखान्वितैः द्विजवरैः संसेविते शाश्वते सौख्यापादिनिखेदभेदिनि सुधासारैः फलैर्दीपिते चेतः पक्षिशिखामणेत्यजवृथा सञ्चारम् अन्यैरलं नित्यं शङ्करपादपद्मयुगली नीडे विहारं कुरु आकीर्णेन खराजिकान्तिविभवै हृद्यत्सुधा वैभवैः आधौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिवधू गणैश्च रहसि स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंसगिरिजा नाथाङ्घ्रिसौधान्तरे शम्भुद्यानवसन्तसङ्गिनी हृदा रामे अघजीर्णच्छदाः सस्ता भक्तिलताच्छटा विलसिताः पुण्यप्रवालश्रिताः दीप्यन्ते गुणकोरका जपवचः पुष्पाणि सद्वासना ज्ञानानन्दसुधामरनन्दलहरी संवित्फलाभ्युन्नतिः नित्यानन्दरसालयं सुरमुनिस्वान्ताम्बुजाताश्रयं स्वच्छं सद्विजसेवितं कलुषहृत् सद्वासनाविष्कृतं शम्भुद्यानसरोवरं व्रजमनो हंसावतंसस्थिरं किं क्षुद्राश्रयपल्वलभ्रमण सञ्जातश्रमं प्राप्यसि आनन्दामृतपूरिता हरपदाम्भोजालवालोद्यता स्थैर्योपघ्नमुपेत्य भक्तिलतिकां शाखोपशाखान्विता उच्चैर्मानसकायमानपटली माक्रम्य निष्कल्मषा नित्याभीष्टफला भ्रवतु मे सत्कर्मसंवर्धिता सन्ध्यारम्भविजृम्भितं श्रुतिर्शिरा स्थानान्तराधिष्ठितं सप्रेमभ्रमराभिराममसकृत् सद्वासनाशोभितं भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतं सेवे శ్రీగిరిమల్లికార్జున మహాలింగం శివాలింగితం. ఈ వీడియోలో 1 నుంచి 50 వరకు చెప్పుకున్నాము. 51 నుంచి 100వ శ్లోకం వరకు నెక్స్ట్ ఉన్న వీడియోలో ఉంటుంది. తప్పులు లేకుండా పదాలుగా నేర్చుకోండి. మెల్లిగా చదువుతూ ఒక్కొక్క అక్షరాన్ని గమనిస్తూ ఉండండి. ఓం నమః శివాయ.